शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परश्रदं विघ्नं विघ्नन्ति सततं विश्वत्सेनं तमाश्रये व्यासं वसिष्ठनक्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातन्तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे ध्यानम् क्षीरोदन्मत्प्रदेशे श्रुतिमणिविलसत्सैकते मौक्तिकानाम् माराक्लिप्तासनस्तस्फटिकमणिभैर्माप्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादर्गणगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्योचनेऽग्रे कर्णावाशा शिरोद्योर्मुखमपि दहनो यस्य वासेयमग्निः अन्तस्थं यस्य विश्वं सुरनरकगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विश्वमेशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं रश्मीकान्तं कमलनयनं योगिहृद्यारम्यम् वन्दे विश्वं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्यरीकायकाक्षं विष्णुं वन्दे सर्वलोकैकनाथम् सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीवेक्षणं सहायवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्रानन्तदुर्बाहुं श्रीवत्साङ्गिकवक्षसम् रुक्मिणी सत्यमाभ्यां सहितं कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परस्मै ब्रह्मणे नमः ॐ विश्वस्मै नमः विश्वं विष्णुर्वषट्कारो भूतमव्यमवत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च भूतानां परमाकृतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदामेका प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः स
दिवस्थानुभूतादिर्निधिरप्ययः सम्भवो भावनो हताप्रभव प्रभुरीश्वरः स्वयम्भो शम्भुरादित्य पुष्कराक्षो महास्वरः अयान्निधनो धाता विधाता भ्रातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्त्वष्टा सविश्वस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षप्रदधरः प्रभूतस्त्रिरघुद्धामा पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्श कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वनेता प्रजाभवः आसंवत्सरो ज्ञान प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धिः सर्वाभिरच्युतः ऋषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुवना सत्यसमात्मा सम्यक् समः अमोघः पुण्डरीकाक्षो वृषधर्मा वृषाकृतिः रुद्रो भौशिला बभ्रुर्विश्वयोनिश्रमा अमृतः शाश्वतस्थानुर्वरायोः महातपा सर्वगः सर्वविभानु विश्वत्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राविष्णुर्भोजनं भोक्ता सविष्णुर्जगदादिजः अनघो विजयो देवा विश्वयोनि पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघशुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्वो कृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माघवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्विजिः अनिर्देश्यवपुश्रीमानमेयात्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गनिः अनिरुद्धस्वरानन्दो गोविन्दो गोविनाथपतिः हरिर्जिद्रमनोहंसः सुपर्णो कुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् शिरः अयो दुर्मक्षणशासा विश्रुतात्मा सुरारिः गुरुगुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्वद्भिः वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रवात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्तनः सहस्रवर्तको वह्निरनिलोढरणीधरः सुप्रसादः प्रसन्नात्मा विश्वविश्वभुक्तिभुः सत्कर्ता सत्कृतः साधुर्जन्मुर्नारायणोदयः असङ्ख्येयो विपणीयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिरः सिद्धिसाधनः विषायै वृषभो विष्णुर्विषकर्मा वृषोदरः वर्धनो वर्धमानश्च विलिप्तः श्रुतिसागरः सुभुजो रुद्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः शिविविष्णप्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुर्भवो भानुः
ఔషధంధర్మపరాక్రమః భూతభవ్యభవన్నాథ అవయ పావనో నరః కామః కామకృత్కాండః కామకామప్రద ప్రభుః యుగాంతికృత్యుగావర్తో నైకమాయో మహాశ్రయః అదృశ్యో వ్యక్తరూపశ్చ సహస్రధితరన్వయిః ఇష్టో విశిష్టశ్రిఖండీ నహుషో వృషః క్రోధః క్రోధకృత్కర్తా విశ్వబాహుర్మహీధరః అచ్యుతప్రథితప్రాణః ప్రాణదో వాసమానుజః అపాన్యదిరధిష్ఠానం అప్రమత్తప్రతిష్ఠితః స్కందస్కందధరో దుర్యో వరదో వాయువాహనః వాసుదేవో బృహద్భానురాదిదేవ పురందరః అశోకస్తారణస్తారశూరశౌర్యగణేశ్వరః అనుపూరశ్రతావర్త పద్మీ పద్మనిభేక్షణః పద్మనాభోయ విన్నాక్ష పద్మగర్భశరీరభృత్ మహద్ధుర్వృద్ధో వృద్ధాత్మా మహాక్షో గరుడధ్వజః అతులశ్శరథో భీమస్సమయజ్ఞోహభిర్హరిః సర్వలక్షణలక్షణ్యో లక్ష్మీవాన్సమితిర్జయః వీక్షరో రోహితో మాధో హే దుర్గామోదరః సహ మణీధరో మహాభాగో వేగవానవికాశనః ఉద్భవక్షోపణో ఏవ శ్రీగర్భపరమేశ్వరః కరణం కారణం కర్తా వికర్తా గమనో గుహః వ్యవసాయో వ్యవస్థానః సంస్థానస్థానదో ధ్రువః పరద్యుత్పరమస్పష్టస్తుష్టపురుషశివేక్షణః రామో విరామో విరదో ఆర్గో నేయో నయోనయః వీరశక్తిమహాంశేషో ధర్మో ధర్మవిదుత్తమః వైకుంఠ పురుష ప్రాణ ప్రాణద ప్రణవ ప్రణుః హిరణ్యగర్భశతృత్నో వ్యాప్తో వాయురథోక్షజః ఋతుసుదర్శనకాల పరమేష్ఠీ పరిగ్రహ ఉగ్రః సంవత్సరో యక్షో విశ్రామో విశ్వయక్షిణః విస్తారస్తావరస్తాణు ప్రమాణం బీజమప్యయం అర్థోనర్థో మహాకోశో మహాభోగో మహాధనః అనిర్విణ్ణస్తవిష్టో భూధర్మయోగో మహామతః నక్షత్రేభిర్నక్షత్రీ క్షమక్షామః సమీహనః యజ్ఞయజ్ఞోమహేభ్యశ్చ క్రతుఃసక్రం సతాంగతిః సర్వదర్శీ విముక్తాత్మా సర్వజ్ఞో జ్ఞానముత్తమం సుహృదః సుముఖః సూక్ష్మః సుఘోషః సుకృతః సుహృద్ మనోహరో హితక్రోధో వీరహాహుర్వితారణః స్వాపనః స్వవశో వ్యాపీ నైకాత్మా నైకకర్మకృత్ వత్సలో వత్సలో వత్సీ గర్భగర్భోధనేశ్వరః ధర్మగుధర్మకృద్ధర్మీ సహస్రమక్షరం అవిజ్ఞాతా సహస్రాంశుర్విధాతా కృతలక్షణః గర్భస్థిరే సత్వస్థ సింహో భూతమహేశ్వరః ఆదిదేవో మహాదేవో దేవేశో దేవపృత్పురుః ఉత్తరో గోపతిర్గోక్త జ్ఞానగమ్యః పురాతనః శరీరభూతభృద్గోక్త కపీంద్రో భూరిదక్షిణః సోమకో మృగపః సోమః పురుజిత్ పురుసత్తమః వినయో జయః సత్యసంధో దాశార్హః సాత్వదాంపతిః జీవో వినేతా సాక్షీ ముకుందో మితవిక్రమః అంభో నిధిరనంతాత్మా మహో దర్శయోన్నతః అజో మహార్హ స్వాభాగ్యోజితామిత్రప్రమోదనః ఆనందో నందనో నందస్తత్యధర్మాభిక్రమః మహర్షి కపిలాచార్య కృతజ్ఞో మేదినీపతిః త్రిపదస్త్రిదశాధ్యక్షో మహాశృంగకృతాంతకృత్ మహావరాహో గోవింద సుషేణ కనకాంగజీ.
गुह्योगभीरोगहनोगुप्तश्चक्रगदाधरः वेधासाङ्गो यतकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् मगहानन्दी हनुमानी हयायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुखल्पाकण्डपरशुद्धारुणो द्रविणप्रदः त्रिवस्कृत्सर्वधिप्यासो वाचस्पतिरयो निजः त्रिसामा सामकः सामा निर्वाणम् एषजम् द्विषत् सन्न्यासकृच्छमः श्रान्तो निष्ठा शान्तिपरायणम् सुभाङ्गश्रान्तितः स्रष्टा कुमुदत्वरेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेपा क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमताम्बरः श्रीधरश्रीश्रीनिवास श्रीनिधिश्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्येत्यश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरीशश्चतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अत्युष्मानच्युतः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रत्युम्नो मितविक्रमः कालदेविनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिमाहरिः कामदेवः कामपारः कामी कान्तकृतागमः अनिर्देश्यवपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महायज्वा महायज्ञो महाविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्ण पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुलेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहवे सद्यतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पदो तृप्तो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्तिर्दीतमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शतानयः एवो नैकः सवः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गली वीरः विषमः शून्यो कृताशीरचनश्चनः अमानी मानदो मान्यो लोकस्वामी त्रिलोककृत् सुमेधामेधजो धन्यः सत्यमेधाकलाधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो विग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविलेखकारः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गस्तुतं दुस्तं दुर्वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रक्षणाभः सुलोचनः
अर्को वाजसन श्रृंगी जयंत सर्वविजयी सुवर्णमिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महारथो महागतो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यपावनोनिलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुभ्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यक्रोधोदुम्बरो श्रद्धश्चालूरान्ध्रनिषूदनः सहस्राक्षिः सप्तदिग्वः सत्यैधा सप्तवाहनः अमूर्तिरनभोचिन्द्यो भयकृद्भयनाशनः अणुबृहत्कृशस्थूलो गुणभृङ्गिर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो रम्यो रमेदानवः अपराजितः सर्वसहो नियन्तायमो यमः सत्त्ववान् सात्त्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिस्सुरुचिर्हुतमुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा मह्यी लोकाधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कपिलव्ययः स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोद्रः कुण्डली चक्री विक्रम्योजितशासनः अक्रूरपेशो दक्षो दक्षिणक्षलिनाम्बरः विद्वत्तमो पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरवारक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो नन्दश्रीतिरमन्यो नयापः सर्वश्रोतभेदात्मा विशोव्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जनो जनजन्मादिर्भीमो भीमपराक्रमः आधारजनयोधाता पुष्पः स प्रजागरः ऊर्ध्वः स तथाचार प्राणद प्रणवर्पणः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञमृत्यज्ञकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञाङ्ककृत्यज्ञगुह्यम् अन्यमन्नादेव च आत्मयोनि स्वयं जातो वैकाणसामगायनः देवहीनन्दनः सृष्टा क्षिदेश पापनाशनः शङ्खभृन्नन्दकी चक्री शाङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायणमोऽस्तु ते अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुभावेन रक्ष रक्ष महाप्रभुः।